अपना विश्वसनीय न्यूज चैनल राष्ट्रीय नवाचार। वयो भवाय च नमः शंकराय महेशगराय च नमः शिवाय च शिवधराय च यजमयो भवाय च नमः शंकराय च महेशगराय च नमः शिवाय च शिवधराय च जन्धनो गवर्धिनो विशल्यो भाणवा उदाहने धन्य च इगवाभुजति गङ्गते जाते धीर्मदुष्टमास्ते बभूवदे धनुः दयास्मान् विश्वादक्वा महेश्मया परिभुजा। वयो भवाय च नमः शंकराय महेशगराय च नमः शिवाय च शिवधराय च यजमयो भवाय च नमः शंकराय च महेशगराय च नमः शिवाय च शिवधराय च जन्धनुः गवर्धिनो विशल्यो भाणवा उदाहने धन्य च इगवाभुजति गङ्गते जाते धीर्मदुष्टमास्ते बभूवदे धनुः दयास्मान् विश्वादक्वा महेश्मया परिभुजा। वयो भवाय च नमः शंकराय महेशगराय च नमः शिवाय च शिवधराय च यजमयो भवाय च नमः शंकराय च महेशगराय च नमः शिवाय च शिवधराय च जन्धनुः गवर्धिनो विशल्यो भाणवा उदाहने धन्य च इगवाभुजति गङ्गते जाते धीर्मदुष्टमास्ते बभूवदे धनुः दयास्मान् विश्वादक्वा महेश्मया परिभुजा। वयो भवाय च नमः शंकराय महेशगराय च नमः शिवाय च शिवधराय च